श्रीव्यासराज विरचित यन्त्रोद्धारक वायुस्तुति। नमामि दूतं रामस्य सुखदं च सुरद्रुमम् श्रीमारुतात्मसम्भूतम् विद्युत्काञ्चनसन्निभम् पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणम् रामप्रियतमं देवं भक्तेष्टप्रदायकम् नानारत्नसमायुक्तम् कुण्डलादिविराजितम् 32 स्वर्णपीठविराजितम् 30 कोटिबीजसंयुक्तम् 12 प्रतिष्ठितम् पद्मासनस्थितम् देवम् षट्कोणमण्डलमध्यगम् चतुर्भुजम् महाकायम् सर्ववैष्णवशेखरम् गदाभयकरम् हस्तौ हृदि स्तो सुकृताञ्जलिम् हंसमन्त्रप्रवक्तारम् सर्वजीवनियामकम् प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकम् सर्वदाभीष्टदातारम् सतां वै दृढमाहवे अञ्जनागर्भसम्भूतम् सर्वशास्त्रविशारदम् कपीनां प्राणदातारम् सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारम् लङ्कादाहनतत्परम् लक्ष्मणप्राणदातारम् सर्ववानरयूथपम् किङ्कराः सर्वदेवाद्या जानकीनाथस्य किङ्करम् वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्याः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमत्पादाम् हेमकान्तिसमप्रभम् व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यम् स्तोत्रं भक्त्या द्विजोत्तम वाञ्छितं लभतेऽभीष्टम् षण्मासानन्तरं खलु पुत्रार्थी लभते पुत्रम् यशोर्थी लभते यशः विद्यार्थी लभते विद्याम् धनार्थी लभते धनम् सर्वथा मास्तु सन्देहो हरिः साक्षि जगत्पतिः यः करोत्यत्र सन्देहम् स याति नरकम् ध्रुवम् यन्त्रोद्धारकस्तोत्रम् 16 श्लोकसंयुतान् श्रवणम् कीर्तनम् वा सर्वपापै प्रमुच्यते इति श्रीव्यासराजकृत यन्त्रोद्धारक हनुमत्स्तोत्रम् सम्पूर्णम्। श्रीकृष्णार्पणमस्तु।